श्रीराधा सुधानिधि। यस्याः कदापि वस्नाञ्चल खेलनोत् धन्यातिधन्यपवनेन कृतार्थमानि योगीन्द्रदुर्गं गतिर्मधुसूदनोऽपि तस्या नमोऽस्तु वृषभानु भुवो दिशेऽपि। ब्रह्मेश्वरादिसुदुरूहपदारविन्द श्रीमत्परागपरमाद्भुतवैभवाय सर्वार्थसाररसवर्षि कृपार्द्रदृष्टे सतस्या नमोऽस्तु वृषभानु भुवो महिम्ने। यो ब्रह्मा रुद्रशुक नारद भीष्ममुख्यैरालक्षितो न सहसा पुरुषस्य तस्य सद्यो वशीकरणचूर्णमनन्तशक्तिं तं राधिकाचरणरेणु मनुस्मरामि। आधाय मूर्धनि यदा पुरुदारगोप्यः तान्यं पदं प्रियगुणैरपि पिचमौले भावोत्स्वेन भजतां रसकामधेनुं तं राधिकाचरणरेणुमहं स्मरामि। दिव्यप्रमोदरससारनिजाङ्गसङ्ग पीयूषवीचिनिचयैरभिषेचयन्ति कन्दर्पकोटिशरमूर्छितनन्दसूनु सञ्जीवनी जयति कापि निकुञ्जदेवी। तन्नः प्रतिक्षणचमत्कृतचारुलीला लावण्यमोहन्महामधुराङ्गभङ्गी राधाननं हि मधुराङ्गकलानिधान माविर्भविष्यति कदा रससिन्धुसारम्। यत्किङ्करीषु बहुशः खलु काकुवाणी नित्यं परस्य पुरुषस्य शिखण्डमूले तस्या कदा रसनिधेर्वृषभानुजाया सततकेलिकुञ्जभवनाङ्गणमार्ज्ञिस्याम। वृन्दानि सर्वमहतामपहाय दुराद वृन्दाटवीमनुसर्प्रणयेन चेतः सत्तारणीकृतसुभावसुधारसौघम् राधाभिधानमिह दिव्यनिधानमस्ति। केनापि नागर्वरेण पदे निपत्य सम्प्रार्थितैकपरिरम्भरसोत्सवाय सद्भ्रूविभङ्गमतिरङ्गनिधे कदा ते श्रीराधिके नहिर्नहीति गिरशृणोमि। यत्पादपद्मनखचन्द्रमणिछटाया विस्फूर्जितं किमपि गोपवधूष्वदर्शि पूर्णानुरागरससागरसारमूर्तिः सा राधिका मयि कदापि कृपां करोतु।